ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्री ब्रह्म संहिता ब्रह्मरत्न। ईश्वरा परमो कृष्णा सच्चिदानंद विग्रह अनादिरादि गोविंदा सर्वकारण कारणं चिंतामणि प्रकर सदृश सुकल्पवृक्षं लक्षावितेषु सुरवीरविपालयन्तं लक्ष्मी सहस्रशतसंभ्रमसेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि। धेनुकनन्तमरविन्ददलायताक्षं बर्हावतां समसितां मृदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलशदम्बनमालवंशी रत्नाङ्गदां प्रणयकेलिकलाविलासं श्यामं त्रिमङ्गललितं नियतो प्रकाशं गोविन्दमादिपुरुषं तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवित्तमन्ति पश्यन्ति पान्ति कलयन्ति चिरं गगन्ति गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभं दुर्लभमात्मवक्तं गोविन्दमादिपुरुषं तमहं भजामि। पन्थास्तु कोटिशतवत्सरसम्प्रगम्य वायोरथापि मनसा मुनिपुङ्गवानं सोऽपि अस्ति यत्प्रवदसिन्नविचिन्ततत्त्वे गोविन्दमादिपुरुषं तमहं भजामि। एकोऽप्यसङ्गचेतुं जगदन्नकोटिं यच्चक्तिरस्ति जगदन्नचराचरन्तः अन्धान्तरस्थमरणाचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसभृतिभाविताभि स्थाविर्येव निजरूपतया कलाभि गोलकेन निमसत्तकिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमार्जुनोच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं क्षेमसुन्दरमचिन्तगुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि। यस्सोऽर्णवापुरवत् जगदण्डकोटिं कोटिशेषभूषदादिविभूतिवृन्दं तद्ब्रह्मनिष्कलमनन्तशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि। मायाहि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदवितायमाना सत्त्वावलम्बिफलसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि। गोलकनाम्नि जगामृतले च तश्च देवी महेशहरिदां सुतेषु तेषु ते ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि। सृष्टिस्थितिप्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि विवर्ति दुर्गा इच्छानुरूपमपि यस्य च तिष्ठति स गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा दधिविकारविशेषयुगत् सञ्जायते न हि तदा पृथगस्ति हेतुः यं सम्मुतामपि तत्समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि। दीपार्चिदेव हि दशाकलमभ्युपेत्य दीपायत बिभ्रते तस्ताधिगमहि विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि। यकारणानवजलगजति स्म युग निद्रामनन्तजगदण्डशर
मनसीति जगत्प्रयाणि यस्मात् भवन्ति विभवन्ति विशन्ति अंशु गोविन्दमादिपुरुषं तमहं भजामि धर्मोतपापनिचयसुतयस्तपांसि ब्रह्मादितपतगाय वदाश्च जीवा यत्तत्मात्रमेव प्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्ररूपमतलेन्द्रमहासकलमा वन्दामरूपफलदाजन्मातनोति कर्माणि निर्करोति किन्तु जगत्ति वाजां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रणयादिभीति लक्ष्यन्नमुहुगुरुगौरवसेयविभावै सञ्चिन्ततस्य चन्द्रशं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि गोविन्दमादिपुरुषं तमहं भजामि गोविन्दमादिपुरुषं